नमस्कार मित्राणि शुभसन्ध्या। तो गतदिने वयं प्रायः शतानां संस्कृतशिक्षणपद्धतीनां प्रश्नानाम् अभ्यासं कृतवन्तः। अद्य वयं पुनश्च इतोपि 30 प्रश्नान् अत्र आलोचनां कुर्मः। तर्हि आरम्भं कुर्मः। ततः पूर्वं वदामि, यदि भवन्तः अत्र नूतनाः सन्ति, संस्कृतनियुक्तिसम्पर्कीयसूचनाः प्राप्तुम् इच्छन्ति, तर्हि इदानीमेव संस्कृत मीडियम् इन्स्टाग्राम् मध्ये अनुकरणं कुर्वन्तु। प्रत्यहः अहं तत्र एकमेकं नियुक्तिसम्पर्कीयसूचनां प्रेषयामि। पुनश्च PDF आदिकं भवतु अथवा नियुक्तिसम्पर्कीय अड्वर्टैस्मेण्ट् भवतु, तत्सर्वं भवन्तः टेलिग्राम्तः प्राप्स्यन्ते एव। तर्हि आरम्भं कुर्मः। पश्यामः प्रथमः प्रश्नः किम् अस्ति। प्रथमप्रश्ने अस्ति, विश्वे सर्वाधिकं परिष्कृतं परिनिष्ठितं सुनिश्चितं च उच्चारणविधानं कस्याः भाषायाः भवति। अत्र प्रश्नं करोति कस्यां भाषायां किं भवति। ये शब्दाः सन्ति ते शब्दाः सम्पूर्णरूपेण परिष्कृताः सन्ति, परिनिष्ठिताः सन्ति, सुनिश्चिताः सन्ति, उच्चारणयोग्याः अपि सन्ति। एतादृशा व्यवस्था कस्यां भाषायाम् अस्ति। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति, संस्कृतस्य इति। संस्कृतस्य ये शब्दाः सन्ति ते शब्दाः किं भवन्ति, परिष्कृताः सन्ति, पुनश्च परिनिष्ठितं भवन्ति, पुनश्च सुनिश्चितम् अपि भवति। अतः अत्र सम्यक् विकल्पः किं भवति, संस्कृतस्य इति। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नं पश्यन्तु। अत्र किं वदति, पाठशालाविधेः सन्दर्भे असत्यकथनम् अस्ति। विधीनां तु विषये भवतां ज्ञानं स्यात् इति चिन्तयामि। यथा प्रत्यक्षविधिः अस्ति, परोक्षविधिः अस्ति, व्याकरण अनुवादपद्धतिः भवति, तद्वदेव एका पद्धतिः अथवा विधिः भवति पाठशालाविधिः इति। पाठशालाविधिसम्पर्के एतेषु किम् असत्यकथनम् इति प्रश्नं करोति। पाठशालाविधिसन्दर्भे एकं स्वतन्त्र वीडियो अपि कुर्मः अग्रिमसमये। अत्र वदति, अस्य विधेः प्रयोगः पाठशालासु, विद्यापीठेषु, आश्रमेषु, मठेषु च अभवत्। इत्युक्ते पाठशालाविधेः प्रयोगः पाठशालासु मध्ये पुनश्च विद्यापीठेषु, आश्रमेषु भवति। अस्मिन् विधौ विद्या सन्धिरूपेण प्रवचन च संसाधनरूपे स्वीक्रियते। इदं गुरुकुलपद्धति, पण्डितपद्धति, व्याकरणपद्धति नाम्ना अपि ज्ञायते। अस्मिन् विधौ आचार्यः उत्तररूपे, अन्तेवासिनः च पूर्वरूपे स्वीक्रियते। पश्यामः चेत् एकवारं सर्वेषां विकल्पान् एकवारं पश्यन्तु। पाठशाला पद्धति इदानीमपि किं भवति, अथवा पूर्वमपि पाठशालासु अथवा विद्यापीठेषु, आश्रमेषु, मठेषु एव भवति स्म। पूर्वम् अस्माकं शिक्षाव्यवस्था मठमध्ये, आश्रममध्ये एव आसीत्। अतः प्रथमः विकल्पः सम्यक् अस्ति। पश्यन्तु, अत्र असत्यमिति वदति किल। परवर्ती प्रश्नः अस्ति, अस्मिन् विधौ विद्या सन्धिरूपे, प्रवचनं च संसाधनरूपे क्रियते। एतस्यां विधिमध्ये किं भवति, या विद्या अस्ति सा विद्या किं भवति, सन्धिरूपेण एव प्रयोगं भवति, प्रवचनरूपेण अपि व्यवहारं भवति एव। इमं गुरुकुलपद्धति, पण्डितपद्धति, व्याकरणपद्धति नाम्ना अपि ज्ञायते। एषा पद्धतिः पुनश्च किं भवति, गुरुकुलपद्धतिरूप नाम्ना अपि प्रसिद्धं भवति, पण्डितपद्धति नाम्ना अपि प्रसिद्धं भवति, व्याकरणपद्धति नाम्ना अपि प्रसिद्धं भवति। इत्युक्ते एते नाम पाठशालाविधेः पर्यायवाचिशब्दानि एते सन्ति एव। अतः तृतीयविकल्पमपि सत्यं भवति। अस्मिन् विधौ आचार्यः उत्तररूपे, अन्तेवासिनः च पूर्वरूपे स्वीक्रियते। एतत् अन्तिमविकल्पः अशुद्धं भवति। अन्तिमे किं भवेत्, अस्मिन् विधौ आचार्यः पूर्वरूपम्, अन्तेवासिनः उत्तररूपं, तदेतद् परिवर्तितम् अस्ति एव। अतः अत्र सम्यक् विकल्पः किं भवति, चतुर्थविकल्पः एव अत्र शुद्धं भवति। एतत् स्मरणे स्थापयन्तु। अत्र शुद्धं विकल्पं किं भवेत्, न चतुर्थविकल्पः एव। परवर्ती प्रश्नं प्रति गच्छामः। अध्यापकेन निर्दिष्टपुस्तकस्य पत्रिकायाः गद्यांशस्य प्रतिलिपिकरणं कथ्यते। अध्यापकः अस्ति, सः एकस्य पुस्तकस्य, निर्दिष्टपुस्तकस्य अथवा पत्रिकायाः अथवा एकस्य गद्यांशस्य प्रतिलिपिकरणम् अवगच्छन्तु। जेरोक्स् इति वक्तुं शक्नुमः एव। जेरोक्स् मध्ये यथा अस्ति तथा लेखनं भवति, तथा आगच्छति, तदेव उच्यते प्रतिलिपि इति। प्रतिलिपिकरणं किं कथ्यते, श्रुतलेख, अनुलेख, प्रतिलेख, दृष्टान्तलेख। प्रत्येकविकल्पस्य अर्थमपि अवगच्छन्तु। यथा श्रुतलेखे अत्र श्रुत्वा लेखनीयं भवति। अतः अत्र किं प्रति इति शब्दमेव न आगच्छति। अतः प्रथमविकल्पम् अशुद्धम् अस्ति। अनन्तरम् अस्ति अनुलेख इत्युक्ते अनन्तरं लेखनीयं। यथा एकं वाक्यम् उपरि अस्ति, तस्य अधः लेखनीयम्, अथवा कृष्णफलके लिखितम् अस्ति तदेव लेखनीयम्। एतद् अनुलेखः भवति। इत्युक्ते वर्ड् बुक् इति वक्तुं शक्नुमः। परवर्ती समये अस्ति प्रतिलेख।
प्रतिलेखः अनुलेखमध्ये सामान्यप्रभेदः भवति, अधिकप्रभेदः नास्ति, सामान्यप्रभेदः अस्ति। प्रतिलेखमध्ये पुस्तके यथा लिखितं भवति तथैव लेखनीयं। टिप्पणीपुस्तिकायां भवतु यथा तत्र उल्लिखितम् अस्ति तथैव दृष्टलेखनम् इति कुत्रचित् अपि वयं वक्तुं शक्नुमः एव, दृष्टलेखः इति। परवर्तिसमये अस्ति दृष्टः अनुलेखः, पश्यामः किन्तु तस्य अनुलेखनं करणीयम् इत्युक्ते तद् कृष्णफलके अस्ति तद् दृष्ट्वा लेखनीयं तद् उच्यते। अतः अत्र सम्यक् विकल्पः अस्ति प्रतिलेखः इति। प्रतिलिपिकरणम् इत्युक्ते प्रतिलेखः इति उच्यते एव। परवर्ती प्रश्नः अस्ति लिखितपरीक्षायां प्रश्नाः सन्ति निबन्धात्मकप्रश्नः, लघुत्तरात्मकप्रश्नः, वस्तुनिष्ठात्मकप्रश्नः अथवा सर्वे। लिखितपरीक्षायां यदा वयं लिखामः तदा कीदृशाः प्रश्नाः भवन्ति? लेखनकार्ये अस्माकं निबन्धात्मकप्रश्नाः भवन्ति, अत्र संशयः नास्ति। लघुत्तरात्मक इत्युक्ते एकेन वाक्येन उत्तरं लिखतु अथवा वाक्यद्वयेन उत्तरं लिखन्तु, तादृशाः अपि प्रश्नाः सन्ति, अतः अत्रापि संशयः नास्ति। परवर्तिसमये भवति वस्तुनिष्ठप्रश्नाः, तत्र वस्तुनिष्ठप्रश्नाः अपि भवन्ति, तान् अपि वयं लिखामः, अतः सम्यक् विकल्पः तत्र भवति सर्वे इति। इत्युक्ते लिखितपरीक्षायां निबन्धात्मकप्रश्नाः भवन्ति, लघुत्तरात्मकप्रश्नाः भवन्ति, पुनश्च वस्तुनिष्ठात्मकप्रश्नाः अपि भवन्ति, अतः सम्यक् विकल्पः भवति सर्वे इति। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नं किम् अस्ति पश्यन्तु, पञ्चमः प्रश्नः अस्ति कीदृशः प्रश्नः अधीतपूर्वसानां पुनः क्षणमेकं पुनः स्मरणाय उपयुज्यन्ते? कीदृशः प्रश्नः अधीतपूर्व अंशानां पुनः स्मरणाय उपयुज्यन्ते? विचार उत्तेजक प्रश्नाः, पुनश्च अस्ति स्मृतिप्रश्नाः इति। विचार उत्तेजक प्रश्नाः, स्मृतिप्रश्नाः, विकासात्मकप्रश्नाः, अवबोधप्रश्नाः, एवं प्रकारेण चत्वारः विकल्पाः सन्ति। कीदृशः प्रश्नाः अधीतपूर्वांशानां पुनः स्मरणाय उपयुज्यते? अत्र सम्यक् विकल्पः किं भवति? स्मृतिप्रश्नाः इति। स्मृतिप्रश्नाः एव स्मरणाय उपयुज्यन्ते। प्रश्ने एव उत्तरमस्ति, किञ्चित् तत्र केवलं ध्यानं दातव्यं भवति। स्मृतिप्रश्नः एव किं भवति? स्मरणाय एव उपयोजिताः भवन्ति एव। पाठ्ययोजनाः आविर्भावः इति राजनीति, गेस्टल् मनोविज्ञानं, समाजशास्त्रम् अथवा संस्कृतम्। अत्र सम्यक् विकल्पः अस्ति गेस्टल् मनोविज्ञानम् इति। एतस्मिन् विषये एकं स्वतन्त्रं सत्रमपि स्थापयामः। परवर्ती प्रश्नः अस्ति पश्यन्तु अनुवादशिक्षणस्य उद्देश्यानि सन्ति छात्राणां व्याकरणसम्बन्धज्ञानं, शब्दकोशस्य च बुद्धीकरणं, हिन्दीभाषया संस्कृतस्य च वाक्यानां तुलनात्मकज्ञानप्रदानं, संस्कृतसाहित्यम् आधुनिकविचारे पुष्टिकरणम् अथवा एतानि सर्वाणि। अत्र वदति अनुवादशिक्षणस्य किम् उद्देश्यं भवति? अनुवादशिक्षणस्य यदि वयम् उद्देश्यं पश्यामः, अनुवादशिक्षणे छात्राः व्याकरणसम्बन्धस्य ज्ञानवर्धनं भवतु, पुनश्च शब्दकोशस्य वर्धनं भवतु, एतत् तेषां लक्ष्यं भवति। द्वितीयं भाषाद्वयस्य अपि ज्ञानं भवतु, अर्थात् हिन्दीभाषायै ज्ञानं भवतु, संस्कृतभाषायै ज्ञानं भवतु, उभयोः ज्ञानं भवतु, पुनश्च तुलनात्मकमपि ज्ञानं ते प्राप्नुवन्तु, एतदपि तेषां लक्ष्यं भवति। संस्कृतसाहित्यं पुनश्च आधुनिकविचारेः पुष्टिकरणम्, एतदपि तेषाम् एकं लक्ष्यं भवति। अतः सम्यक् विकल्पत्र किं भवति नाम एतानि सर्वाणि इति। इत्युक्ते अनुवादशिक्षणं किमर्थं भवति इत्युक्ते व्याकरणज्ञानस्य वर्धनं भवतु, शब्दकोशस्य वर्धनं भवतु, तत्तु एकं लक्ष्यं भवति एव। पुनश्च उभयोः भाषयोः एव ज्ञानप्राप्तिः भवतु, तदपि लक्ष्यं भवति। पुनश्च संस्कृतसाहित्यम् आधुनिकविचारे पुष्टिकरणम्, एतदपि लक्ष्यं भवति। परवर्ती प्रश्नं पश्यन्तु कस्मिन् विधौ एकः जनः मातृभाषायां वदति, अन्यं जनं तस्य अनुवादः संस्कृतभाषायां वदति? व्याख्याविधि, तुलना अनुकरणविधि, द्विभाषिविधौ, पाठ्यपुस्तकविधौ। अत्र प्रश्नं करोति सा का पद्धतिः अस्ति? यस्यां पद्धत्यां किं भवति नाम एकः जनः किं करोति, मातृभाषायां वदति, तस्य अनुवादः संस्कृतभाषया अन्य एकः करोति। व्याख्याविधि, तुलनानुकरणविधि अथवा द्विभाषिविधि अथवा पाठ्यपुस्तकविधि। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? द्विभाषिकविधिः इति। अर्थात् अत्र भाषाद्वयस्य एव प्रयोगः भवति। एतस्मात् कारणात् एतत् किम् उच्यते? द्विभाषाविधिः इति। भाषाद्वयं चलति, एकं मातृभाषा भाषा अस्ति ओडिया, अन्यस्य भाषा अस्ति संस्कृतम्, अथवा कश्चन विदेशं प्रति गतवान्, विदेशे किं भवति? अमेरिकादेशे एकः जनः आङ्ग्लभाषया वदति, अपरः जनः संस्कृतेन वदति, तदेव उच्यते द्विभाषाविधिः इति। परवर्ती प्रश्नं प्रति गच्छामः।
ध्वन्यात्मकशब्दैः विचाराणां प्रकटनम् एव भाषा इति कः वदति? ध्वन्यात्मकशब्दैः विचाराणां प्रकटनं भाषा इति कस्य मतम् अस्ति? स्वीट् महोदयस्य, प्लेटो महोदयस्य, गान्धी महोदयस्य, पतञ्जलि महोदयस्य। अत्र पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? स्वीट् महोदयस्य। भाषाशिक्षणसिद्धान्ते अहं स्वतन्त्रं वीडियो अपि निर्मितवान्, तदपि इदानीम् उपलभ्यते वाय् बटन् मध्ये गत्वा द्रष्टुम् अर्हन्ति। भाषासन्दर्भे कः किम् उक्तवान् इत्यादि विषये तत्र सम्यक् रूपेण उल्लिखितः भवति एव। अस्तु, परवर्ती प्रश्नं पश्यामः। पद्यपाठयोजनायां कीदृशाः प्रश्नाः न भवन्ति? पद्यपाठयोजनामध्ये कीदृशाः प्रश्नाः तत्र न आगच्छन्ति? विचारविश्लेषणात्मकप्रश्नः, तुलनात्मकप्रश्नः, सौन्दर्यानुभूतिप्रश्नः अथवा केन्द्रीयभावस्य प्रश्नः। सम्यक् विकल्पत्र किं भवितुमर्हति? भवन्तः अपि वक्तुं शक्नुवन्ति एव। पद्यपाठयोजनायां के प्रश्नाः न आगच्छन्ति? पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? विचारविश्लेषणात्मकप्रश्नः। अस्माकं पद्यपाठयोजनामध्ये तुलनात्मकप्रश्नः आवश्यकी भवति, पुनश्च सौन्दर्यानुभूति यथा प्राप्यते तदर्थमपि व्यवस्था भवति, केन्द्रीयभाव आधारित अपि प्रश्नाः भवन्ति, किन्तु विचारविश्लेषणात्मकप्रश्नाः तत्र न आगच्छन्ति। अतः सम्यक् विकल्पः अत्र भवति प्रथमः विकल्पः एव। परवर्ती प्रश्नं पश्यन्तु। संस्कृतकाव्यशिक्षणे अधिकं महत्त्वं वर्तते। काव्यशिक्षणस्य किम् अस्माकम् अधिकं महत्त्वम् अस्ति? मुख्यमहत्त्वं स्वरवाचनस्य, काव्यपाठनस्य, वैचारिकविश्लेषणस्य, मौनवाचनस्य। काव्यशिक्षणस्य महत्त्वं किम् अस्ति? भवन्तः अपि वक्तुम् अर्हन्ति एव। वयं काव्यं किमर्थं पठामः? काव्यपठनस्य महत्त्वपूर्णम् उद्देश्यं किं भवति? नाम सस्वरवाचनम् इति एकं लक्ष्यं भवति अस्माकं। सस्वरवाचनम् अस्माकम् एकं लक्ष्यं भवति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। दण्डान्वयविधौ दण्डः कस्य सूचकः? दण्डान्वयविधिः तु भवन्तः अवगच्छन्ति इति चिन्तयामि। व्याकरणशिक्षादाने प्रयोगः भवति। अतः दण्डान्वयपद्धतिमध्ये दण्ड इत्युक्ते कस्य सूचकः भवति? अर्थस्य, वाक्यस्य, शब्दस्य, लघुडस्य। पश्यामः चेत् अत्र दण्ड इति शब्दस्य किम् अर्थं भवति इत्युक्ते दण्ड इति शब्दस्य अर्थम् आगच्छति अत्र लघुकाष्ठखण्डः, क्षम्यतां, लघुकाष्ठखण्डवत् रेखावत् यथा भवति तथैव दण्ड इति उच्यते। दण्ड इति शब्दस्य अर्थः किम् अर्थं भवति इत्युक्ते कर्ता, एकः भागः अत्र भवति कर्ता, अनन्तरम् आगच्छति अन्तिमभागे भवति क्रिया, मध्ये विशेष्य, विशेषण, कर्मपदम् अन्ये सर्वे भवन्ति। अतः यतोहि एतत् किम् अस्ति? रेखारूपेण एव अस्ति। क्षम्यतां, दण्ड इत्युक्ते किं? यथा लघुकाष्ठखण्डः रेखावत् भवति तदेव एतद् अस्ति। अतः एतस्य नाम भवति दण्डः इति। दण्ड इति शब्दस्य अर्थः किं भवति? वाक्य इति। वाक्य किं भवति? वाक्यं कदापि एवं न आगच्छति। वाक्यं सर्वदा एकस्मिन् एव पङ्क्तिमध्ये भवति। अतः तदेव दण्डान्वयविधौ दण्ड इति कस्य सूचकः इत्युक्ते दण्ड इति शब्दः वाक्यस्य सूचकः भवति। अस्तु, परवर्ती प्रश्नं पश्यामः। कस्मिन् विधौ शिक्षकः शब्दान्, मूलशब्द, मूलधातु, उपसर्गान्, प्रत्ययान् विश्लेषणं कृत्वा अध्यापयति? प्रश्नोत्तरविधि, अव्याकृतविधि, उद्बोधनविधि अथवा टीकाविधि। एका विधि अस्ति अत्र शिक्षकः शब्दान्, मूलशब्दः, मूलधातु, उपसर्ग, प्रत्यय इत्युक्ते पश्यन्तु अत्र अधिकाधिक कीदृशाः प्रश्नाः सन्ति इत्युक्ते अस्माकम् अत्र अधिकाधिकः तत्र सम्यक् विकल्पः किं भवति? अव्याकृतविधिः इति। क्षम्यताम्, एकं क्षणं। अव्याकृतविधिः इति तदुच्यते एव। परवर्ती प्रश्नं प्रति गच्छामः। स्वाध्यायप्रणाल्याः सोपानानि सन्ति। क्रियान्वयनं, नियोजनं, मूल्याङ्कनं, सर्वाणि इति। अत्र प्रश्नं करोति स्वाध्यायप्रणाल्याः सोपानानि सन्ति इत्युक्ते स्वाध्यायपन्थे के सोपानानि सन्ति, के अंशाः सन्ति? क्रियान्वयनं भवति, नियोजनं भवति, मूल्याङ्कनम् अपि भवति। अतः सम्यक् विकल्पत्र किं भवति? सर्वाणि इति भवति। स्वाध्याय इत्युक्ते स्वयम् अध्ययनम् एव स्वाध्यायः। यः स्वयम् अध्ययनं करोति तदेव किम् उच्यते? स्वाध्यायः इति उच्यते। स्वाध्यायस्य के अंशाः सन्ति इत्युक्ते क्रियान्वयनं भवति, कार्यस्य क्रियान्वयनं भवति, चिन्तनम् आगच्छति, चिन्तनस्य क्रियान्वयनं भवति, क्रियान्वयनात् परं तत्र नियोजनं भवति, पुनश्च अन्तिमे मूल्याङ्कनं भवति। अतः अत्र सम्यक् विकल्पः किं भवति? सर्वाणि इति उच्यते एव। अर्थात् एते सर्वे सन्ति एव तत्र संश्लिष्टाः, अतः सर्वाणि इति उच्यते एव। परवर्ती प्रश्नं प्रति गच्छामः। उदाहरणानां प्रस्ताव, निरीक्षणं, नियमनिर्धारणं, परीक्षणं, सोपानानि कस्य नामानि? अत्र चत्वारि विकल्पाः सन्ति। तेषु चतुर्षु विकल्पेषु प्रारम्भिकसमये कस्मिन् विधिमध्ये उदाहरणम् आगच्छति, अनन्तरं प्रस्तावः भवति, निरीक्षणं भवति, नियमनिर्धारणम्, अन्तिमे परीक्षणं। पञ्चसोपानानि सन्ति एव।
एतादृशी सोपानानि कस्य विधेः एव अंशाः सन्ति। अत्र पश्यन्तु प्रत्यक्षविधि, आगमनविधि, भण्डारकरविधि, प्रत्यक्षनिगमनविधि। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? आगमनविधिः एव अत्र सम्यक् विकल्पः भवति। अर्थात् आगमनविधिमध्ये किं भवति? व्याकरणशिक्षादाने एतस्य पद्धतेः प्रयोगः भवति। प्रारम्भिकसमये उदाहरणं तत्र एकम् उपस्थापनीयम्, उदाहरणात् परं तस्य निरीक्षणं, पुनश्च नियमनिर्धारणं तत्र करणीयम्, अन्तिमे परीक्षणं करणीयमेव। अतः उदाहरणं यत्र आगच्छेत् तत्र भवन्तः वक्तुं शक्नुवन्ति सा पद्धतिः आगमनपद्धतेः एव अंशः अस्ति इति। अस्तु, प्रत्यक्षपद्धतिमध्ये भवन्तः अवगच्छन्ति प्रायः त्रीणि सोपानानि सन्ति। केषुचित् स्थानेषु हर्बटीय पञ्चपद्धते अपि प्रयोगः भवति इति उल्लिखितः भवति। भण्डारकरपद्धतिमध्ये अपि समानरूपेण अत्र अनुवादस्य एव अधिकः प्रयोगः भवति। प्रत्यक्षविधेः निगमनविधिः एतस्य एव सम्पूर्णं विपरीतम् अस्ति एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। अत्र तु भवन्तः ज्ञातवन्तः एव, उदाहरणं, निरीक्षणं, पुनश्च नियमनिर्धारणं, परीक्षणम्, एतानि कुत्र आगच्छन्ति इत्युक्ते एतेषां सर्वेषाम् आगमनं भवति आगमनविधेः इति। परवर्ती प्रश्नं प्रति गच्छामः। असत्यं वर्तते, एतेषु किम् असत्यं भवति? व्याकरणशिक्षणस्य श्रेष्ठविधिः आगमननिगमनविधिः अथवा नियमीक्रियते छात्रैः अव्याकृतिविधिः औपचारिकशिक्षणम् अथवा व्याकरण अनुवादविधिः प्राचीनविधिः। चत्वारः सन्ति एव। एतेषु असत्यं किम् अस्ति? पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? संशयः नास्ति, आगमननिगमनविधिः एव व्याकरणशिक्षादाने प्रचलति, अत्र संशयः कस्यापि न भवेत् एव। अव्याकृतिविधिः अनौपचारिकशिक्षणे एव चलति, अत्रापि संशयः न भवेत्। व्याकरण अनुवादविधिः एतदपि प्राचीनशिक्षणविधिः। अतः सम्यक् विकल्पः अत्र किं भवति? नियमीक्रियते, छात्रैः नियमीक्रियते, एतदेव अत्र श्रुतं भवति एव। परवर्ती प्रश्नं पश्यन्तु। उच्चस्तरीयकक्षासु संस्कृतव्याकरणशिक्षणस्य कः विधिः उपयुक्तः? उच्चस्तरीयकक्षामध्ये भवन्तः पाठयन्तः सन्ति। कक्षाविषये तु भवतां सम्यक् ज्ञानं स्यात् इति चिन्तयामि। अर्थात् कक्षा इत्युक्ते प्राथमिक भवति, अनन्तरम् आगच्छति उच्चप्राथमिक, अनन्तरं भवति माध्यमिक, पुनश्च भवति उच्चमाध्यमिक। अत्र वदति उच्चस्तरीयकक्षासु इत्युक्ते हायर् क्लास् मध्ये संस्कृतव्याकरणशिक्षणस्य कः विधिः उपयुक्तः? कस्य विधेः प्रयोगं वयं कर्तुं शक्नुमः एव, अथवा कः विधिः उत्तमविधिरूपेण तत्र प्रयोगः भवति? माण्टेश्वरीविधिः, चित्रविधिः, निगमनविधिः, अभिनयविधिः। अत्र व्याकरणप्रश्नविकल्पान् दृष्ट्वा भवन्तः उत्तराणि वक्तुं शक्नुवन्ति एव। पश्यन्तु, अत्र व्याकरणपाठनाय एका एव अत्र विधिः लिखितमस्ति, तदुच्यते निगमनमिति। अर्थात् माण्टेश्वरीविधिः तु लेखनकार्ये चलति, चित्रविधिः अस्माकम् अपि अत्र आवश्यकता नास्ति, प्रतिलिपिः भवति, पुनश्च अस्ति अभिनयः। अतः सम्यक् विकल्पः किम् अस्ति? नाम व्याकरणपाठनाय सम्यक् पद्धतिः यदि का अस्ति तर्हि सा पद्धतिः भवति एव अस्माकं निगमनपद्धतिः इति। परवर्ती प्रश्नः अस्ति। अत्र किञ्चित् क्रमसङ्ख्या किञ्चित् अत्र तत्र अभवत्। व्याकरणपाठयोजनायां नास्ति, व्याकरणपाठयोजनास्य अन्तर्भुक्तं न भवति। छात्राणां शब्दभण्डारस्य अभिवर्धनम् एतद् आवश्यकं भवति, अतः अयं विकल्पम् अशुद्धं भवति। शुद्धश्रुतलेखनस्य योग्यता उत्पादनम् एतदपि आवश्यकं भवति। शुद्धलेखनीयम् अस्ति किल, शुद्धतनिमित्तं तु व्याकरणस्य आवश्यकता अस्ति, अतः अयं विकल्पमपि अशुद्धं भवति। विचार अभिव्यक्तेः उत्पादनं, विचारम् अभिव्यक्तिं कर्तुं स्वकीयं चिन्तनं प्रकटनार्थं शक्ति इत्युक्ते व्याकरणशक्तेः आवश्यकता। पुनश्च अन्तिमे वदति अत्यधिक धन अर्जनं कर्तुं मतोत्पादनं। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? व्याकरणपाठ्ययोजनायाः अंशः न भवति इत्युक्ते अन्तिमविकल्पः एव। अत्यधिकं धनार्जनं कर्तुं क्षमता उत्पादनम् एव किं भवति? अस्माकं व्याकरणशिक्षणस्य अन्तर्भुक्तः एव न भवति एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। 9. प्रश्नः अस्ति। पारायणविधेः प्रयोगः शिक्षणे कदा भवति? पारायणविधिः भवन्तः अवगच्छन्ति। पारायणविधिः यथा रामचरितमानसस्य पारायणं भवति, गुरुकुलेषु इदानीमपि तद् अमरकोशस्य पारायणं भवति, रामचरितमानसस्य पारायणं भवति, पुनश्च रघुवंशपारायणं भवति। एवं प्रकारेण पारायणं चलति एव। पारायणस्य प्रयोगः शिक्षणे कदा भवति? शिक्षणसमये अथवा शिक्षण उपरान्त, शिक्षणात् पूर्वे अथवा न कोऽपि। भवन्तः अपि अत्र सम्यक् विकल्पः किं भवितुम् अर्हन्ति भवन्तः वक्तुं शक्नुवन्ति एव।
पारायणं कदा भवति? पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? पारायणस्य कार्यक्रमः आवश्यकता न आवश्यकता इत्युक्ते कदा भवति? शिक्षण उपरान्त, शिक्षणात् परम् एव पारायणम् एव करणीयमेव। परवर्ती विंशति प्रश्नः अस्ति, किमस्ति पश्यन्तु। वाचने कुशलता परीक्षणम् अस्यां परीक्षायाः भवति। वाचने सः कियत् नाम सुदृढः अस्ति अथवा सम्यक् अस्ति, पुनश्च तस्य कियत् कुशलता अस्ति, एतत् सर्वं परीक्षा कर्तुं का परीक्षा आयोजिता भवति? मौखिकपरीक्षा, निबन्धात्मकपरीक्षा, मेलापपरीक्षा अथवा संयोजनात्मक प्रश्नः। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? वाचनस्य कुशलतां यदि वयं परीक्षणं कर्तुम् इच्छामः, तदर्थम् अस्माकं किम् आवश्यकं भवति इत्युक्ते अत्र मौखिकपरीक्षा, वाचनपरीक्षा यदि भवन्तः कर्तुम् इच्छन्ति तत्र किम् आवश्यकम् इत्युक्ते मौखिकपरीक्षा एव आवश्यकी भवति। परवर्ती प्रश्नं पश्यन्तु। अर्थात् वाचनकुशलता भवान् वक्तुं कियत् सक्षमः अस्ति तदर्थं मौखिकपरीक्षा एव आवश्यकी अस्ति। तदर्थं लिखितपरीक्षा भवति चेत् तेन लाभः न भवति। प्रश्नादेव स्पष्टताम् आगच्छति। परवर्ती प्रश्नः अस्ति, पश्यन्तु। श्यामफलकस्य अधिक उपयोगनिमित्तं परामर्शः कस्मिन् सिद्धान्ते अस्ति? श्यामफलकस्य अधिकाधिकप्रयोगनिमित्तं कस्मिन् सिद्धान्ते उल्लिखितः अस्ति? अभ्याससिद्धान्ते, सक्रियतायाः सिद्धान्ते, रुचेः सिद्धान्ते अथवा मौखिककार्यस्य सिद्धान्ते। चत्वारः विकल्पाः सन्ति एव। अभ्यासस्य सिद्धान्ते, सक्रियतायाः सिद्धान्ते, रुचेः सिद्धान्ते, मौखिककार्यस्य सिद्धान्ते। भवन्तः अपि अत्र वक्तुम् अर्हन्ति, अत्र किं सम्यक् विकल्पः भवितुम् अर्हति? श्यामफलकस्य अधिकाधिक उपयोगनिमित्तं परामर्शः रुचेः सिद्धान्ते एव उल्लिखितः अस्ति। अत्र सम्यक् विकल्पः भवति रुचिसिद्धान्ते एव एतस्मिन् विषये एव उल्लिखितः भवति, श्यामफलकस्य अधिकाधिकप्रयोगनिमित्तमेव। तत्र किं भवति? श्यामफलकस्य एकं साक्षात् उदाहरणं वदामि। यदा अहं विद्यालये छात्रान् पाठयन् आसं तस्मिन् समये अहं श्यामफलकस्य तथा प्रयोगः न कुर्वन् आसम्, अधिकाधिकं मौखिककार्यं कुर्वन् आसम्। ये उत्तमाः छात्राः आसन् ते तु खातिकायां लिखन्तः आसन्, किन्तु ये दुर्बलाः छात्राः आसन् ते खातिकायां न लिखितवन्तः। कारणं किम्? अहं वेगेन वदामि अथवा मम शब्दस्य अपि स्पष्टतां तेषां निकटे न भवति, किन्तु यदा अहम् अनुभूतवान् छात्राः न लिखन्ति, अनन्तरं तत्र श्यामपट्टस्य एव प्रयोगम् आरम्भं कृतवान्। अनन्तरं मया दृष्टं यत् छात्राः बहु सम्यक् रूपेण लिखन्ति, अतः रुचेः सिद्धान्ते एव एतत् अंशविशेषः भवत्येव। परवर्ती अस्ति, संस्कृतम् अस्ति। संस्कृतमेकं किम् अस्ति? सरलः प्रश्नः एव अस्ति। संस्कृतम् अस्माकं किम् अस्ति इति प्रश्नं करोति। पश्यामः चेत् तत्र किं भवति? विश्लेषणात्मकभाषा अथवा संरचनात्मकभाषा, विमर्शात्मकभाषा अथवा संश्लेषणात्मकभाषा। चत्वारः विकल्पाः सन्ति। संस्कृतम् एका का अस्ति? पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? अस्माकं संस्कृतभाषा भवति। चतुर्थः विकल्पः संश्लेषणात्मकभाषा इति। संस्कृत एका संश्लेषणात्मकभाषा भवति। परवर्ती प्रश्नः अस्ति, भाषा अध्ययनार्थम् अन्तिमप्रयत्नः भवति। यदि भवन्तः यदि भाषां पठितुम् इच्छन्ति तत्र अन्तिमप्रयत्नः किम् अस्ति? भाषणं, लेखनं, वाचनं, श्रवणं। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? भाषा अध्ययनार्थम् अन्तिमः प्रयत्नः भवति लेखनम् इति। प्रारम्भिकसमये आगच्छति श्रवणं, द्वितीय आगच्छति भाषणं, तृतीय आगच्छति पठनं, चतुर्थे आगच्छति लेखनम्। अतः अत्र भवन्तः वक्तुं शक्नुवन्ति एव भाषा अध्ययनार्थम् अन्तिमः प्रयत्नः भवति लेखनम् इति। अतः सम्यक् विकल्पः अत्र किं भवति? भाषा अध्ययनार्थम् अन्तिमप्रयत्नः किं भवति? लेखनमेव अस्माकं भाषा अध्ययनस्य अन्तिमः प्रयत्नः भवति। चतुर्णां पुनश्च एकवारं स्मारयामि। श्रवणं, भाषणं, पठनम्, अन्तिमम् आगच्छति एव लेखनम्। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्ने वदति, प्रथमराष्ट्रीयशिक्षानीतेः प्रादुर्भावः अभवत्। प्रथमराष्ट्रीयशिक्षानीतिः कदा आविष्कारः भवति अथवा कदा आविर्भावः भवति? 1936 तमवर्षे अथवा पुनश्च वदति 1986 तमवर्षे, 1968 तमवर्षे अथवा 1988 तमवर्षे। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? भवन्तः वक्तुं शक्नुवन्ति 1936 अथवा 1936 अथवा 1986, 1968, 1988। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? 1968 तमवर्षे भारते प्रथमराष्ट्रीयशिक्षानीतेः प्रयोगः प्रादुर्भावः 1968 तमवर्षे एव भवति एव। अत्र तृतीयविकल्पः एव, क्षम्यताम्। परवर्ती प्रश्नं पश्यन्तु। परवर्ती प्रश्ने किं वदति?
शैक्षिक अनुसन्धान प्रशिक्षण परिषद कतमे वर्षे आन्तरिकमूल्याङ्कनस्य उपरि बलं दत्तम्। एतत् प्रश्नं मया पूर्वमपि पृष्टमेव। इतोपि इतः द्वयम् अथवा त्रयं सत्रं यदि भवन्तः स्मरन्ति तत्र एतस्मिन् विषये अहं चर्चां कृतवान् एव। शैक्षिक अनुसंधान प्रशिक्षण परिषद 1975 तम वर्षे एव आंतरिक मूल्यांकनस्य उपरि एव अधिकं बलम् अददात् एव। परवर्ती प्रश्नं पश्यन्तु। स्वातन्त्र्यात् परम् आचार्य नरेन्द्रदेव समिति क्षणमेकं बहुविध मूल्यांकननिमित्तं सर्वप्रथमं कदा अनुशासितं भवति? देशस्य स्वाधीनता तु भवन्तः अवगच्छन्ति 1947 तम वर्षे अभवत् एव। तदनन्तरम् आचार्य नरेन्द्रदेव समिति बहुविध मूल्यांकननिमित्तं सर्वप्रथमं कदा अनुशंसितवती? 1948, 47, 1949, 1950। ये सम्यक् उत्तरम् अवगच्छन्ति, जानन्ति, वक्तुम् अर्हन्ति एव। अत्र सम्यक् विकल्पः भवति 1948 तम वर्षे। 1948 तम वर्षे एव आचार्य नरेन्द्रदेव समिति किं करोति? अत्र बहुविध मूल्यांकननिमित्तमेव सर्वप्रथममेव सूचयति एव। अस्तु, परवर्ती प्रश्नं पश्यामः। प्रश्ने अस्ति रिक्तस्थानपूरणं, सत्यासत्यनिर्णयः, बहुसमस्यासमाधानप्रश्नः च इत्येते प्रकाराः कस्याः परीक्षायाः सन्ति? इत्युक्ते अत्र प्रश्नं करोति एव रिक्तस्थानपूरणम् इत्युक्ते डेस्क फिलअप, फिलिंग द ब्लैंक, पुनश्च इत्येते प्रकारकः कस्य परीक्षायाम् आगच्छन्ति? सत्यासत्य, ट्रू एंड फॉल्स, चत्वारि विकल्पाः भवन्ति, तेषाम् उत्तरं नाम समाधानकरणीयम् इत्यादि कुत्र आगच्छन्ति? शलाकापरीक्षायाः, वस्तुनिष्ठपरीक्षायाः, निबन्धपरीक्षायाः, अत्यन्तक्षरिपरीक्षायाः। अत्यन्तसरलः प्रश्नः अस्ति। एतादृशप्रश्नः मया पूर्वमपि अभ्यासं कारितमेव। अत्र पश्यामः चेत् अत्र सम्यक् विकल्पः भवति वस्तुनिष्ठपरीक्षायाः। परीक्षणम् अस्माकं द्विविधं भवति, लिखितनिबन्धपरीक्षा, अन्य एकं भवति वस्तुनिष्ठपरीक्षा इति। अतः रिक्तस्थानपूरणं, सत्यासत्यनिर्णयः, बहुसमाधानप्रश्नाः इत्येते प्रकारकः प्रश्नाः कुत्र आगच्छन्ति इत्युक्ते वस्तुनिष्ठपरीक्षायाः एव एते किं भवन्ति? अंशः एव सन्ति। अतः सम्यक् विकल्पः भवति द्वितीयविकल्पः एव। परवर्ती प्रश्नं प्रति गच्छामः। छात्राः श्रवणापेक्षया पठने अधिकं ज्ञानं समुपार्जयन्ति इति परामर्शः विद्यते। एतत् सत्यमस्ति। छात्राः श्रवणापेक्षया पठनेन अधिकं ज्ञानं प्राप्नुवन्ति। अतः भवन्तः PDF इच्छन्ति। किमर्थं PDF इच्छन्ति इत्युक्ते श्रवणात् अधिकं किम् आवश्यकं भवति? पठनम् आवश्यकम् अस्ति। अतः भवन्तः PDF आदिकम् इच्छन्ति। अतः श्रवणापेक्षया पठनेन अधिकं ज्ञानं लभ्यते इति कुत्र उल्लिखितम् अस्ति? पठनकौशले, श्रवणकौशले, भाषणकौशले, श्रवणकौशले, लेखनकौशले। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? पठनकौशले एव उल्लिखितः अस्ति यत् श्रवणापेक्षया पाठनस्य अधिकं महत्त्वम् अस्ति इति। प्रथमविकल्पः एव अस्ति पठनकौशलम् इति। कदाचित् संशयः भवति बहूनाम्, अत्र स्पष्टतां पुनश्च करोमि। पठनकौशले एव उल्लिखितः अस्ति यत् श्रवणापेक्षया पठनेन अधिकं ज्ञानं लभ्यते इति। केवलं शृणुमः चेत् अल्पकालः एव अस्माकं मनसि भवति एव, किन्तु तद् यदि समानरूपेण यदि वयं पठामः, पुनश्च दृष्ट्वा यदि पठामः, तद् बहुदिनपर्यन्तम् अस्माकं मनसि स्थिरं भवति। अतः श्रवणापेक्षया पठनेन अधिकं ज्ञानं लभ्यते इति पठनकौशलस्य एव विकल्पः किम् अंशः भवति एव। अस्तु, परवर्ती प्रश्नं पश्यन्तु। परिष्कृतप्रश्ननिर्माण अवसरे कस्य उपादेयता वर्तते? एकं परिष्कृतप्रश्नपत्रस्य यदि भवान् निर्माणं कर्तुम् इच्छति तदर्थं कस्य अत्यधिक आवश्यकता अस्ति? ज्ञानात्मकपक्षस्य, भावात्मकपक्षस्य, क्रियात्मकपक्षस्य अथवा उपर्युक्तपक्षत्रयस्य। एकम् उत्तमं यदि भवान् किं कर्तुम् इच्छति? प्रश्नपत्रस्य निर्माणं कर्तुम् इच्छति। तदर्थं कस्य आवश्यकता भवति इत्युक्ते एतेषां सर्वेषाम्। इत्युक्ते ज्ञानात्मकप्रश्नाः ज्ञानयुक्ताः भवन्तु, विषयसम्बन्धीया, तदेव ज्ञानात्मक उच्यते। भावात्मकः इत्युक्ते यथा प्रश्नः आगच्छति खलु, कालिदासस्य रचना कीदृशी आसीत्, अथवा मेघदूतस्य विषये भवतां मतं किम् अस्ति, एतत् सर्वं भवति भावात्मक इति। क्रियात्मक इत्युक्ते एते प्रश्नाः क्रियायुक्ताः भवन्ति। यथा कालिदासस्य रचनाशैली यथा आसीत् तथैव भवान् एकं पद्यं लिखतु। एतत् सर्वं किम् उच्यते? छात्राणां ज्ञानस्य वर्धनक्षेत्रे सहायिका भवति। अतः अत्र भवन्तः वक्तुम् अर्हन्ति एते सर्वे एकम् उत्तमप्रश्नपत्रस्य लक्षणं प्रश्नः ज्ञानात्मकः स्यात्, भावात्मकः स्यात्, क्रियात्मकः अपि स्यात्। अतः अत्र सम्यक् विकल्पः किं भवति? चतुर्थविकल्पः एव भवति एव। अतः सम्यक् विकल्पः अत्र भवति
ऑप्शन डी एव परिष्कृतप्रश्नपत्रनिर्माणावसरे कस्य उपादेयता वर्तते इत्युक्ते उपयुक्त पक्षत्रयस्य ज्ञानात्मक भावात्मक क्रियात्मक एतेषां सर्वेषामेव आवश्यकता भवति एव। परवर्ती प्रश्नः अस्ति संस्कृतशिक्षणे मूल्याङ्कनस्य प्रयोजनम् अस्ति सामान्यशिक्षणं प्रशिक्षणं विश्लेषणात्मकशिक्षणम् अथवा उपचारात्मकशिक्षणं। संस्कृतशिक्षणे मूल्याङ्कनस्य प्रयोजनम् अस्ति किमर्थम्? अत्र प्रश्नं करोति मूल्याङ्कनस्य आवश्यकता किमर्थमस्ति इति। एतदेव पश्यन्तु, संस्कृतमेव विस्मरन्तु। शिक्षणे मूल्याङ्कनस्य आवश्यकता किमर्थमस्ति इत्युक्ते उपचारात्मकशिक्षणार्थं। यदि कुत्रचित् समस्या भवति तस्य उपचारनिमित्तमेव मूल्याङ्कनस्य आवश्यकता भवति एव। अतः सम्यक् विकल्पः भवति उपचारात्मकशिक्षणम् इति। अस्तु मित्राणि, एतदेव अद्यतनसत्रमासीत् यत्र वयं प्रायः 30 प्रश्नान् आलोचितवन्तः। पुनश्च अग्रिमसत्रे इतोपि अन्यान् प्रश्नान् आलोचनां कुर्मः। तावत्पर्यन्तं विरमामि मित्राणि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। यदि सत्रं सम्यक् आसीत् मित्रैः सह शेर् कर्तुम् अर्हन्ति। धन्यवादः, शुभरात्रि, मिलामः पुनः।